चतुर्मुखमुखाम्भोजवदहंसवधूर्मम मनसि रमतां नित्यं सर्वशुक्ला सरस्वती। भासकवेः प्रतिमानाटकस्य चतुरः अंकान् वयं पूर्वम् अत्राक्ष्म। अद्य अवशिष्टं भागं वयं वीक्षामहे। तत्र आश्चर्यं किमिति चेत् भासः अयोध्याकाण्डस्य कथायाः वर्णनाय चतुरः अंकान् स्वीचकः, किन्तु तदुत्तरम् अरण्यकाण्ड, किष्किन्धाकाण्ड, सुन्दरकाण्ड, युद्धकाण्डानां चतुर्णामपि कथां त्रिषु अंकेषु संक्षिप्ततया उक्तवान् इति। तत्र कारणं प्रायशः किमिति चेत् प्रतिमानाटकम् इति प्रतिमानां प्राधान्यं वर्तते इति। आदिमभागे विशालतया कथाम् उक्तवान्। अत्र तु संक्षेपेण रामायणकथाम् अत्र वदति अवशिष्टेषु त्रिषु अंकेषु। तत्र अरण्यकाण्डकथायां शूर्पणखायाः भङ्गः, खरदूषणादि वधः, तदनन्तरं काञ्चनमृगेण रामस्य वञ्चना इति एतत् सर्वमपि तत्र केवलं सूचनारूपेण दीयते। मुख्यः व्यत्यासः कः इति चेत् भासेन मारीचस्य कथा न कथ्यते। मारीचः काञ्चन मृगरूपेण आगतः इति वाल्मीकिरामायणे दृश्यते। अत्र तथा नास्ति। यदा रामः मारीचवधार्थं काञ्चनमृगरूपस्य मारीचस्य वधार्थं गतः, लक्ष्मणश्च सः तत्र गतः, तदा रावणः आगमिष्यति सीताम् अपहर्तुम् इति तथा वाल्मीकिरामायणे दृश्यते। अत्र तथा कथा नास्ति। पूर्वमेव रावणः अत्र आगच्छति। काञ्चनमृगस्य आगमनात् पूर्वमेव रावणः अत्र आगच्छति। ब्राह्मणरूपेण आगत्य रामं पश्यति। मूलरामायणे तथा नास्ति, किन्तु अत्र प्रतिमानाटके तादृशः विशेषः दृश्यते। अपि च तादृश काञ्चनमृगः मारीचस्य रूपम् इति नास्ति। अत्र एतस्मिन् सन्दर्भे लक्ष्मणः सीतारामाभ्यां सह आसीत् इत्यपि नास्ति। लक्ष्मणः कुलपतेः आगमनकाले स्वागतं कर्तुं क्वापि गतः इति तत्र कथ्यते। कुलपतिः कः इति न उच्यते। कुलपतेः महर्षेः स्वागताय क्वापि पूर्वमेव गतः इत्येव वर्तते। सीतारामौ द्वावेव आश्रमे वर्तेते। आदौ तु काचन तापसी तत्र वर्तते इति दृश्यते। इति कथायां परिवर्तनं भासेन कृतम् इति अस्माभिः मनसि प्रथमं ध्येयम्। एवञ्च आदौ अस्मिन् पञ्चमे अंके सीता वृक्षकाणां
जलसेचनार्थं तत्र गच्छति। तत्र कयाचन तापस्या साकं तस्याः सम्भाषणं भवति इति आरम्भः भवति। अत्र कथा आरम्भः भवति। तदानीं रामः तत्र आगत्य आदौ एवं वदति, त्यक्त्वा तां गुरुणा मया च रहितां रम्याम् अयोध्यां पुरी उद्यम्यापि ममाभिषेकमखिलं मत्सन्निधाव आगतः रक्षार्थं भरतः पुनर्गुणनिधिस्तत्रैव सम्प्रेषितः कष्टं भोः नृपतेर्धुरं सुमहति एकः समुत्कर्षति इति रामः वदति। एवञ्च गुरुणा मया च रहिताम् अयोध्यां, गुरुः इति दशरथः, दशरथोऽपि नासीत् रामोऽपि नासीत्, तादृशीं रम्याम् अयोध्यां पुरी ममाभिषेकमखिलं मत्सन्निधौ आगतः रक्षार्थं भरतः पुनः तत्र प्रेषितः मया, गुणनिधिः भरतः प्रेषितः। सः एकाकी भरतः कथं तादृशं भारं वहति इति अस्य विचारः इति अत्र सुमहति एकः समुत्कर्षति इति कथा आरभ्यते। अतः सः चिन्तयति इदानीम् ईदृश अशोकविनोदनार्थम् अवस्थाकुटुम्बिनीं मैथिलीं पश्यामि इति। खलु गता वैदेही, तत्र वैदेही न दृश्यते, किन्तु स्वल्पकालपूर्वं सा तत्र आसीदिति ज्ञायते। कथं ज्ञायते? इमानि खलु प्रत्यग्र अभिषिक्तानि वृक्षमूलानि अधूरगतां मैथिलीं सूचयन्ति। तत्र जलसेचनं कृतं, तादृशं जलं तत्र दृश्यते, भूमौ न तावत् अदृश्यं जातम्, अतः केवलम् अधूरे एव वर्तते, जलं तत्र पूरयित्वा सा गता इति चिन्तयति। तदेव वदति, भ्रमति सलिलं वृक्षावर्ते सफेनम् अवस्थितं त्रिशितपतिता नैते क्लिष्टं पिबन्ति जलं खगाः स्थलम् अभिपतन्ति आर्द्राः कीटाः बिले जलपूरिते नवमलैनो वृक्षाः मूले जलक्षयरेखया इति तत्र वदति। यदि तदानीमेव जलं तत्र सिक्तं तदा कीदृशं लक्षणं भवति इति अत्र ज्ञायते। सलिलं वृक्षावर्ते भ्रमति, एवं निमेषात् पूर्वं तत्र जलं पूरयित्वा सा गता इति। सफेनम् अवस्थितं त्रिशितपतिताः नैते क्लिष्टं पिबन्ति जलं खगाः, तत्र खगाः आगत्य जलं क्लिष्टं न पिबन्ति, अपि तु सुलभं पिबन्ति। स्थलम् अभिलषन्ति आर्द्राः कीटाः बिले, तत्र बिलेषु गन्तुं कीटाः समीपे एव वर्तन्ते, पिपीलिकादयः जलपूरिते नवमलैनो वृक्षाः मूले जलक्षयरेखया, अतः अदूरगता मैथिली इति अहं जानामि। ततः पश्यति अये इयं वैदेही, तस्याः विषये स्वभावनां कथयति। योऽस्याः करश्राम्यते दर्पणेऽपि शनैति खेदं कलशं वहन्त्याः कष्टं वनं स्त्रीजन सौकुमार्यं समं लताभिः कठिनीकरोति। पूर्वं सीता कीदृशी कोमला इति चेत् अलङ्कारार्थं दर्पणं हस्ते गृह्णाति खलु, दर्पणस्यापि भारं सोढुं सा न शक्नोति स्म। तादृशी सीता इदानीं जलपूर्णं घटं वहति, कष्टं वनं, तस्मात् सः किम् अनुमिनोति इति चेत् लताभिः समं स्त्रीजनसौकुमार्यं कठिनीकरोति इति। लताः कोमलाः, तथापि वने अरण्ये यदा भवन्ति तदानीं कष्टं सोढव्यमेव, अतः कठिनी भवन्ति। एवं स्त्रीजनोऽपि कठिनी भवति
तत्र अरण्ये वासेन तादृशं दृढत्वं तस्याः आगतम् इति। तदा मैथिल्याः समीपं गत्वा अपि तपो वर्धते जयत्वार्यपुत्रः इत्यादि। यदि नास्ति धर्मविघ्नः आस्यताम् इदानीं पुत्रः आज्ञापयति। प्रतिवचनार्थिनीमेव त्वां पश्यामि किमिदं तव मुखं पश्यामि चेत् मुखलक्षणेन किमपि प्रष्टुम् इच्छा वर्तते, तदुत्तरम् अपेक्षते इति मुखेन ज्ञायते। किमिदम् इति पृच्छति। तदानीं सीता वदति शोकशून्यहृदयस्यैव आर्यपुत्रस्य मुखरागः किमेतत्। भवतः मुखे शोकस्य सूचना लक्ष्यते। किं कारणं? यदा पत्युः मुखं शोकपूर्णं भवति तदा पत्न्याः चित्ता भवत्येव। किं कारणं तादृशस्य शोकस्य इति पृच्छति। मैथिली स्थाने खलु कृता चिन्ता। स्थाने इति युक्तम् इत्यर्थः। युक्ते द्वे साम्प्रतं स्थाने। तस्मात् यत् या चिन्ता कृता सा युक्ता एव। कृतान्तशय्याभिहते शरीरे तथैव तावद् हृदयं रणो मे नानाफलाः शोकशराभिघाताः तत्रैव तत्रैव पुनः पतन्ति। शरीरं कृतान्तस्य यत् शल्यम् इति स्थूलं तेन सततम् अभिहतं भवति। तस्यापि शरीरं न शाश्वतं। क्षणे क्षणे कृतान्तस्य शूलं तं विध्यति एव। तस्मात् मम हृदये व्रणः वर्तते। शोकरसाभिघाताः नानाफलाः भवन्ति। पुनः पुनः तस्मिन्नेव हृदये पतन्ति। यत्र व्रणः जातः तस्मिन्नेव हृदये पुनः पुनः शोकाः पतन्ति, शोकशराः पतन्ति। कैव सन्तापः? एवम् एतादृशी चिन्ता वर्तते चेत् किं कारणं भवेत् इति सीता पृच्छति। तदा वदति रामः श्वः तत्र भवतः तातस्य अनुसंवत्सरश्राद्धवेदिः। श्वः इति परेद्युः परस्मिन् दिने मम पितुः दशरथस्य सांवत्सरिकं श्राद्धं वर्तते। कल्पविशेषेण निवपनक्रियाम् इच्छन्ति पितरः इति प्रसिद्धिः वर्तते धर्मशास्त्रानुगुण्येन। कल्पेषु कल्पशास्त्रे यथा उक्तं श्राद्धं कर्तव्यमिति तथा पुत्राः करिष्यन्ति इति पितरः अपेक्षन्ते। तत् कथं निर्वर्तयिष्यामि इत्येतत् चिन्त्यते। यदि राजा अयोध्यायाम् अभविष्यत्, यदि तस्य सर्वमपि राज्यानुकूल्यं स्यात् अभविष्यत्, तर्हि सः सर्वमपि कल्पानुगुणेन सः अकरिष्यत्। इदानीं तु अरण्ये वर्तते, सामग्री क्वास्ति, कथं करिष्यामि इत्येव मम चिन्ता। अथवा गच्छन्ति तुष्टिं खलु येन केन त एव जानन्ति हि तां दशामि। इच्छामि पूजां च तथापि कर्तुं तातस्य रामस्य च सानुरूपाम्। येन केनचित् इदानीं केचन पितृर्थं मातृर्थं बहुविधं श्राद्धं कुर्वन्ति। अन्ये तु ब्राह्मणाय किञ्चित् अर्पयन्ति यस्मै कस्मैचित्। अन्ये केवलं नमस्कारेण पूरयन्ति। येन केनचित् पितरः तुष्यन्ति, मम पुत्रः मां स्मृतवान् अस्मिन् दिने, तस्य श्रद्धा वर्तते इति तुष्यन्ति। तथापि यावच्छक्ति तत् कर्तव्यम्।
तादृशस्य चक्रवर्तिनः दशरथस्य यादृशश्राद्धं कर्तव्यं तत् पुत्रस्य रामस्य यदुचितं तादृशं कर्तुम् अहम् इच्छामि। तदा सीता वदति, आर्यपुत्र निर्वर्तयिष्यति श्राद्धं भरतः ऋत्या अवस्थानुरूपं फलोदकेनापि आर्यपुत्रः। तस्य चत्वारः पुत्राः, तर्हि राज्ये वर्तते भरतः अयोध्यायाम्। अतः सः यथाकल्पं ऋषीन् तत्र आहूय समन्त्रं सर्वमपि करिष्यति, यद्यत् कर्तव्यं तत्सर्वं करिष्यति। अत्र अरण्ये रामः फलोदकं समर्प्य तावता श्राद्धं करिष्यति। एतत् तातस्य बहुमततरं भविष्यति। श्रद्धा मुख्या, अतः सः तुष्यति। तदा रामः वदति, मैथिली फलानि दृष्ट्वा दर्भेषु स्वहस्तरचितानि नः स्मारितो वनवासञ्च तातस्तत्रापि रोदिति। अहम् एतादृशम् अल्पं श्राद्धं करोमि। दशरथः पश्यति, पुत्रः केवलं किञ्चित् फलं समर्पितवान्। किमर्थम्? अरण्ये वर्तते, अरण्यम् अहमेव प्रेषितवान् खलु। एतादृशी स्थितिः रामस्य जाता इति अहमेव कारणम् इति कृत्वा तत्रापि दशरथः रोदिति एव, परलोकेपि रोदिति। तदानीं तत्र परिव्राजकवेषः रावणः प्रविशति। एतस्मिन् सन्दर्भे प्रविशति। एष भोः नियतमनियतात्मा रूपमेतद्गृहीत्वा खरवधकृतवैरं राघवं वञ्चयित्वा स्वरपदपरिहीणां हव्यधाराभिवाहं जनकनृपसुतां तां हर्तुकामप्रयामि इति। जनकनृपसुतां जानकीं सीतां हर्तुकामः अत्र प्रयामि, अत्र आगच्छामि। किमर्थं? तादृशः उद्देशः कस्मात् वर्तते? खरवधकृतवैरं राघवं वञ्चयित्वा। खरः, दूषणः, त्रिशिराः इति त्रयः राक्षसाः। तेषां वधं कृतवान् रामः। किमर्थम् इति चेत् एषा शूर्पणखा तत्र गत्वा उक्तवती, मम एतादृशः नासाच्छेदः जातः, अतः भवद्भिः प्रतीकारः कर्तव्यः इति। प्रतीकारं कर्तुं ते आगताः राक्षसाः। तान् राक्षसान् अयं जघान रामः। अतः तादृश खरवधकृतवैरं राघवं वर्जयित्वा स्वरपदपरिहीणां हव्यधाराम् इव आह। हव्यधारा अग्नौ अर्प्यमाणा हविर्धारा सर्वदा मन्त्रसहिता भवति। तादृश मन्त्रहीनां हव्यधारामिव रामहीनां सीताम् अहम् अपहरिष्यामि। स्वरपदपरिहीणां हव्यधारामिव जनकनृपसुतां तां हर्तुकामप्रयामि इति स्व उद्देशं रावणः पूर्वमेव कथयति। एतत् सर्वं रामेण वा सीतया वा न श्रूयते। ततः इदं रामस्य आश्रमपदद्वारं यावदहम् अतिथि समुदाचारम् अनुष्ठास्यामि, अतिथिरूपेण तत्र गच्छामि, तदा रामः मां स्वागतीकरिष्यति इति। अतः अहमतिथिः कोऽत्र भोः इति पृच्छति।
स्वागतम् अतिथये यः कोऽपि अतिथिः आगमिष्यति चेत् स्वागतं वक्तव्यमिति रामः वदति। तदा रावणः स्वयं वदति साधु विशेषितं खलु रूपं स्वरेण इति। यथा रूपं भव्यं वर्तते अस्य स्वरोपे भव्य एव वर्तते, अनयोः आनुरूप्यमस्ति। अये भगवान् परिव्राजकरूपेण आगतः भगवान् भगवन् अभिवादये स्वस्ति इति। भगवन् एतदासनम् आस्यताम्। किन्तु रामः यदा वदति एतदासनम् आस्यताम् इति आज्ञप्त इव अहम् इति रावणः चिन्तयति। तस्य वचनमात्रेण तस्य राजत्वं, पृथ्वीश्वरत्वं, महाविष्णु अवतारत्वम् इति सर्वमपि ज्ञायते। आज्ञप्त इव अस्मि अनेन। प्रकाशं वदति बाढम् इति उपविशति। मैथिली पाद्यमानय भगवते पाद्यं पादाय वारिणि इत्यवरः। अतः पादाय पादक्षालनाय यत् जलमानीयते तत् पाद्यमिति पाद्यमानीयताम्। यथा ज्ञापयति आर्यपुत्रः इत्युक्त्वा इमा आपः इति सा आनयति। शुश्रूषय भगवन्तं तस्य शुश्रूषां कुरु इति यदार्यपुत्रः आज्ञापयति। यदि सा तथा करोति अयं मायारूपेण परिव्राजकरूपेण आगतः, सा माया तस्याः प्रभावेण दूरी भवेत् इति रावणस्य भीतिः। अतः भवतु यमेका पृथिव्यां हि मानुषीणामरुन्धति यस्या भक्तेति नारीभिः सत्कृतः कथ्यते भवान्। इयं पृथिव्यां स्थिता मानुषीणां मध्ये स्थिता अरुन्धति। अरुन्धति वसिष्ठस्य पत्नी अरुन्धति पातिव्रत्ये प्रथमा वर्तते। इयं सीता सा अरुन्धति तु आकाशे वर्तते। इयं सीता पृथिव्यां स्थिता अरुन्धति। मानुषीणां मध्ये स्थिता अरुन्धति। सा अरुन्धति तु नक्षत्राणां मध्ये वर्तते। रामं प्रति वदति यस्याः भर्तेति नारीभिः सत्कृतः कथ्यते भवान्। नार्यः सर्वदा रामं सीतापतिः इति वदन्ति। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय इति मन्त्रिणः ऋषयः प्रजाः कथयन्ति स्म। तत्रत्याः स्त्रियः सीतायाः पतये नमः। सीतायाः पतित्वात् तस्य प्रामुख्यम्। अतः स्त्रीभिः एवं भवति। यस्याः भर्ता सीतायाः भर्तायम् इत्येव रामं ते अभिजानन्ति। तत्कृतः कथ्यते भवान्। तेन हि आनय अहमेव शुश्रूषयिष्ये मैथिलीं प्रति वदति। जलं मह्यं देहि अहमेव तस्य शुश्रूषां करोमि। छायां परिहृत्य शरीरं न लङ्घयामि। तस्य भयं यदि रामः स्पृशति तदानीं मम माया गलिता भविष्यति इति। अतः तस्य छायामपि परिहरामि, तस्य शरीरं न लङ्घयामि। अतः वदति वाचानं वृत्तिः खलु अतिथिसत्कारः। पूजितोऽस्मि आस्यताम्। एतत् सर्वं न अपेक्षितम्। अर्घ्यं पाद्यमिति न अपेक्षितं। वाचा एव मम सत्कारः कृतः। अतः पूजितोऽस्मि आस्यताम्। बाढम् इति उपविशति। तदा यावदहमपि ब्राह्मणसमुदाचारम् अनुष्ठास्यामि इति आत्मनि वदति। आत्मगतं ब्राह्मणरूपेण आगतः तदानुगुण्येन अहं किञ्चिदत्र वक्ष्यामि। भोः काश्यपगोत्रोऽस्मि साङ्गोपाङ्गं वेदम् अधीये।
अंगानि उपांगानि च तानि सर्वाणि अपि अहम् अधीये तेषाम् अध्ययनं करोमि इति। मानवीयं धर्मशास्त्रं, माहेश्वरं योगशास्त्रं, बार्हस्पत्यम् अर्थशास्त्रं, मेधातिथेः न्यायशास्त्रं, प्राचेतसं श्राद्धकल्पं च अधीये। एतत् सर्वं मम विद्यायाः स्वरूपमेतादृशं वर्तते इति स्वप्रशंसां करोति। मानवीयं धर्मशास्त्रमिति मनुधर्मशास्त्रमित्यर्थः। माहेश्वरं योगशास्त्रमिति कथयति। भासस्य दृष्ट्या माहेश्वरं योगशास्त्रं किमिति वयं न जानीमः। बार्हस्पत्यम् अर्थशास्त्रम् इति। तत्र कौटिल्यः अर्थशास्त्रे बृहस्पतिमतं शुक्राचार्यमतम् इति पूर्वेषाम् अर्थशास्त्राणां मतानि उद्धरति। बृहस्पतिना यत् अर्थशास्त्रं कृतं तत् बार्हस्पत्यम् अर्थशास्त्रम् इति। तदहम् अधीतवान् इति अत्र वदति। मेधातिथेः न्यायशास्त्रम् इति। मेधातिथिः इति तस्य न्यायशास्त्रं किमिति वयं न जानीमः। प्रायः तस्य काले, भासस्य काले तत्र न्यायशास्त्रं प्रसिद्धं स्यात्। प्राचेतसं श्राद्धकल्पञ्च। प्रचेतस् वरुणः, प्राचेतसः वस्तुतः वाल्मीकिरपि प्राचेतसः इति नाम वर्तते, तस्य वंशे जातः इति। कश्चित् ऋषिः तादृशः स्यात्, तेन कृतं श्राद्धकल्पञ्च अहम् अधीतवान् इति अयम् आत्मानं परिचाययति। रामः कथं श्राद्धकल्पमिति किमर्थमिति चेत् परेद्युरेव तस्य पितुः श्राद्धं वर्तते। अतः श्राद्धकल्पम् अधीतवान् अयम्। अस्मात् ज्ञातुं शक्यते श्राद्धे किं किं कर्तव्यमिति। श्राद्धकल्पमिति सर्वाः श्रुतिः अतिक्रम्य श्राद्धकल्पे स्पृहा दर्शिता। किमेतत् इति रावणः। मया अर्थशास्त्रं, न्यायशास्त्रं, धर्मशास्त्रम् इति सर्वं कथितं, तत् सर्वं परित्यज्य श्राद्धकल्पस्य विषये पृच्छसि किमर्थमिदं? भगवन् भ्रष्टायां पितृमत्तायाम् आगमः इदानीम् एषः। मम पिता गतः, पितृमत्ता नष्टा। यदा पितृमत्ता नास्ति तदा पितुः श्राद्धं कर्तव्यं। तदर्थं श्राद्धकल्पे मम आसक्तिः। अलं परिहृत्य पृच्छत भवान् तद्विषये किं प्रष्टुमिच्छसि तत् पृच्छतु। भगवन् निवपनक्रियाकाले केन पितुः तर्पयामि? निवपनक्रियाकाले, निवपनं नाम तिलाञ्जलिसमर्पणम्। तिलाञ्जलिसमर्पणकाले कैर्वस्तुभिः अहं पितॄन् तर्पयिष्यामि इति पृच्छति। सर्वं श्रद्धया दत्तं श्राद्धम्। अत्र इदमेव अर्पणीयमिति नास्ति। श्रद्धया दत्तं श्राद्धं। श्रद्धया यत्किमपि दातुं शक्यते। भगवन् अनादरतः परित्यक्तं भवति। विशेषार्थं पृच्छामि। अत्र तथा शास्त्रे उक्तमिति सत्यं, श्रद्धया दत्तं श्राद्धमिति। जलाञ्जलिः अपि अर्प्यमाणः पितॄणां तृप्तये भवति, किन्तु तथा उक्तमिति कृत्वा किमपि अकृत्वा केवलं जलाञ्जलिः न देयः। अतः विशेषार्थं पृच्छामि। तदा रावणः वदति, श्रूयतां विरूढेषु दर्भाः, ओषधीषु तिलाः, कलायं शाखेषु, मत्स्येषु महाशफरः, पक्षिषु वार्ध्राणसः, पशुषु गौः खड्गो वा इत्येते मानुषाणां विहिताः। मनुष्याः एतैः तर्पणं कुर्युः। तत्र अन्यत् किमपि न लभ्यते चेत् भूमौ यानि तृणानि
रोहन्ति तेषु विरूढेषु दर्भाः अर्पणीयाः। एवम् ओषधीषु ओषध्यः फलपाकान्ताः इति तत्र तिलाः ओषधीषु तिलाः शाकेषु कलायम् इति वदति। कलायम् इति किं शाकम् इति न जानामि किन्तु एकं शाकं कलायम् इति। यदि मत्स्याहारः अपेक्षितः तेषु महाशफलः इति मत्स्यविशेषः। पक्षिषु वार्ध्राणसः पशुषु गौः खड्गोव खड्गमृगः इत्येते मानुषाणां विहिताः। खड्गो वा इति उक्तं खलु वा इति अन्यदपि वर्तते इति सूच्यते। भगवान् वा शब्देन अवगतम् अन्यदपि अस्ति इति वा इति उक्तं खलु तस्मात् अन्यदपि अस्ति। प्रभावसम्पाद्यं किन्तु सर्वैः प्राप्तुं न शक्यते। प्रभावबुद्धिः तादृशं प्राप्तुं शक्यते। भगवान् एष एव मे निश्चयः उभयस्यास्ति सान्निध्यं यद्येतत् साधयिष्यति। धनुर्वा तपसि श्रान्ते श्रान्ते धनुषि वा तपः। उभयत्र शक्तः। तपः अपि करोमि धनुरपि आददामि। धनुर्बाणैः यत् साधयितुं शक्यं तद् वर्तते चेत् वदतु। धनुषि श्रान्ते तपसा यत् साधयितव्यं तद्वा वदतु। अहम् उभाभ्यां तत् साधयितुम् इच्छामि किन्तु पितुः यत् अतीव श्रेष्ठं तदेव अर्पयितुम् इच्छामि। सन्ति हिमवति प्रतिवसन्ति। तादृशाः प्राणिनः सन्ति किन्तु ते हिमालयप्रदेशे प्रतिवसन्ति न अत्र दण्डकारण्ये। हिमवती इति ततस्ततः हिमवती क्व विशेषः कथ्यताम्। हिमवतः सप्तमे शृङ्गे प्रत्यक्षस्थाणुशिरः पतित गङ्गाम्बुपायिनः वैदूर्यश्यामपृष्ठाः पवनसमजवाः काञ्चनपार्श्वानां मृगाः। ते हिमालये वसन्ति। तत्र कैलासपर्वते साक्षात् शिवः वर्तते। शिवस्य शिरसि गंगा प्रवहति। सा गंगा भूमिं प्राप्य सर्वत्र प्रवहति किन्तु भूमिपतनात् प्राक् अत्यन्तं परिशुद्धा सा। तादृश गंगाम्बुपायिनः एते मृगाः। प्रत्यक्षस्थाणु स्थाणु इति शिवः प्रत्यक्षस्थाणु शिरपतित गंगाम्बुपायिनः वैदूर्य श्याम पृष्ठाः। वज्रं वैदूर्यम् इति कथ्यते। विदूरभूमिः इति कालिदासः वदति। विदूरभूमिः इति काचन विदूरभूमिर्नवमेघशब्दात् इति कालिदासः कुमारसम्भवे वदति। अतः विदूरभूमौ उत्पन्नानि रत्नानि वैदूर्याणि इति कथ्यते। तादृश वैदूर्यश्यामपृष्ठाः वैदूर्यमिव श्यामं पृष्ठं येषां ते वैदूर्यश्यामपृष्ठाः पवनसमजवाः वायुवेगसमानवेगाः काञ्चनपार्श्वाः नाम मृगाः। यैः वैखानस वालखिल्य नैमिषीयादयः महर्षयः चिन्तितमात्र उपस्थित विपन्नैः श्राद्धानि अभिवर्धयन्ति। एते महर्षयः सन्ति। के वैखानसः इति एकः वैखानसागमः इति वैखानसः इति ऋषिः। वालखिल्याः पुराणेषु एतेषां कथा बहुधा श्रूयते। वालखिल्याः इति। नैमिषीयाः
एतादृशाः विषयाः महर्षयः तैः किमपि अन्यत् न कर्तव्यं श्राद्धं कर्तव्यं काञ्चन मृगाः अत्र आयान्तु चिन्तितमात्रेण उपस्थिताः भवन्ति चिन्तितमात्र उपस्थित तथा उपस्थिताः भूत्वा तत्रैव विपद्यन्ते तदानीमेव एतेषां पुरस्तादेव म्रियन्ते तैः अन्यत् किमपि कष्टं न तेषां मांसेन श्राद्धं कर्तुं ते शक्नुवन्ति श्राद्धानि अभिवर्धयन्ति तैस्तर्पिताः सुतपदं पितरो लभन्ते हित्वा जरां समुपयान्ति हि दीप्यमानाः तुल्यं स्वरैः समुपयान्ति विमानवासम् आवन्तिभिश्च विषयैः न बलात् क्रियन्ते तैः तादृश काञ्चन पार्श्वमृगैः संतर्पिताः पितरः सुतफलं लभन्ते जरां हित्वा दीप्यमानाः खम् आकाशम् उपयान्ति सुरैः समं विमानवासम् अनुभवन्ति आवर्तिभिश्च विषयैः न क्रियन्ते एतादृशं फलं तादृशस्य श्राद्धस्य वर्तते तदा रामः वदति मैथिली आपृच्छपुत्रकृतकान् हरिणान् ध्रुवांश्च विन्ध्यं वनं तव सखीर्दयिताल्ताश्च वत्स्यामि तेषु हिमवद्गिरिकाननेषु दीप्तैरिव औषधिवनैः उपरञ्जितेषु सः वदति सीते आवां तावपि तत्र गच्छामः हिमालयं गच्छामः तत्र वने अहं वत्स्यामि अतः अत्र दण्डकारण्ये तव परिचिताः ये वृक्षाः त्वया पालिताः वृक्षाः लताः मृगाः इति एतेभ्यः सर्वेभ्यः दूरगमनवार्तां दत्वा आपृच्छस्व आप्रच्छनं नाम इदानीं यदि कोऽपि परदेशं गच्छति तदानीं तस्य प्रेषणकाले कथ्यते खलु तथा इदानीम् आपृच्छ यदा यदा यदादिपुत्रः आज्ञापयति सः सर्वदा सिद्धः रावणः वदति कौसल्यामातः अलम् अतिमनोरथेन न ते मानुषेण दृश्यन्ते भवान् हिमालयं गच्छेत् तत्र संशयः किन्तु तावतापि इष्टं न सिद्ध्यति ते काञ्चन पार्श्वाः मृगाः मानुषैः न दृश्यन्ते भगवान् किं हिमवति प्रतिवसन्ति अथ किं तेन हि पश्यतु भोः सौवर्णान् वा मृगांस्तान् मे हिमवान् दर्शयिष्यति भिन्नो मद्बाणवेगेन क्रौञ्चत्वं वा गमिष्यति तत्र हिमवान् मानुषैः न दृश्यते इति भवान् वदति किन्तु हिमालयः स्वयं तान् काञ्चन पार्श्वमृगान् मह्यं दर्शयिष्यति यदि न दर्शयिष्यति तर्हि मद्बाणवेगेन क्रौञ्चत्वं गमिष्यति क्रौञ्चत्वं गमिष्यति इत्यस्य कोऽर्थः क्रौञ्चपर्वतः इति कश्चन पर्वतः अस्य विषये मेघदूते कालिदासोऽपि वदति तत्र क्रौञ्चपर्वतस्य को विशेषः इति चेत् शिवस्य शिष्यौ धनुर्विद्यायां शिष्यौ द्वौ कुमारस्वामी परशुरामश्च तदा परस्पर स्पर्धया तौ बाणविमोचनं कुरुतः बाणान् अस्यतः कुमारेण प्रहितः बाणः क्रौञ्च पर्वतमेव भित्त्वा रन्ध्रं करोति क्रौञ्चरन्ध्रं
इति कालिदासः तत् स्मरति। क्रौञ्चरन्ध्रं क्रौञ्चपर्वते एव अर्थः तत्र रन्ध्रम् अभूत् इति। तथा मद्बाणवेगेन हिमालयः अपि क्रौञ्चसदृशः भविष्यति, तदेव भित्त्वा अहं रन्ध्रं करिष्यामि। आर्यपुत्र ननु दृष्ट्या आर्यपुत्रो वर्धते न तातस्यैतानि भाग्यानि यदि स्वयमिहागत। तत्र कौसल्या मातः तत्र एवं एवं एतेषां सम्भाषणं प्रवर्तते। तस्मिन्नेव काले रामेण उक्तं खलु हिमवन्तं भित्त्वा रन्ध्रं करिष्यामि। भीतः हिमालयः तादृशं काञ्चन पार्श्वमृगं स्वयं प्रेषयिष्यति अत्र। तदा रामः तद्दृष्ट्वा वदति विद्युत् सम्पात एव दृश्यते इति। यथा अस्माभिः आकाशे तटित् विद्युत् दृश्यते तथा तादृशः मृगः तत्र आगतः। रावणः वदति कौसल्यामातः यहस्तमेव भवन्तं पूजयति हिमवान् एष काञ्चनपार्श्वः, एष काञ्चनपार्श्वमृगः, भगवतो बुद्धिरेष इति तं प्रशंसा। दृष्ट्या आर्यपुत्रो वर्तते न तातस्यैतानि भाग्यानि यदि स्वयमिहागतः अर्हत्येष हि पूजायां लक्ष्मणं ब्रूहि मैथिली। मम भाग्यवृद्धिः तो तादस्य दशरथस्य भाग्यवृद्धिः तस्य प्रभावेण अयं मृगः अत्र आगच्छति। अतः मैथिली लक्ष्मणं ब्रूहि, सः गत्वा एनं गृहीत्वा आगच्छतु। सीता आर्यपुत्र ननु तीर्थयात्रातः उपावर्तमानं कुलपतिं प्रति उद्गच्छेति सन्दिष्टः सौमित्रिः। भवता एव तस्मै आज्ञा दत्ता, तत्र तीर्थयात्रातः कुलपतिः उपावर्तते, अतः तस्य स्वागतार्थं गच्छ, प्रत्युद्गच्छ इति त्वया प्रेषितः लक्ष्मणः, अतः लक्ष्मणः अत्र नास्ति। तेन हि अहमेव यास्यामि इति। आर्यपुत्र अहं किं करिष्यामि? शुश्रूषयस्व भगवन्तम्। अस्य भगवान् अत्र वर्तते परिव्राजकः, तस्य शुश्रूषां कुरु, अहं तत्र गत्वा आनयामि। वस्तुतः काञ्चनपार्श्वस्य तत्र आगमनं रावणस्य मायया जातम्। हिमालयः न प्रेषितवान्, रावणस्य मायया। अतः रामः यदा तत्र गच्छति तदा तं दूरं नयति। सः भागः वाल्मीकेः स्वीकृतः अनेन भासेन, किन्तु काञ्चनमृगस्य कथा नूतनतया कथिता। अतः निष्क्रान्तो रामः तं गृहीतुम्। इदानीं रावणः अयम् अर्घ्यमादाय उपसर्पति राघवः, एष इदानीं पूजाम् अनवेक्ष्य धावन्तं मृगं दृष्ट्वा धनुरारोपयति राघवः। अहो बलम्, अहो वीर्यम्, अहो सत्त्वम्, अहो जवः, राम इत्यक्षरैरल्पैः स्थाने व्याप्तमिदं जगत्। मृगयायां तादृश मृगस्य ग्रहणे रामस्य शक्तिः एतादृशी वर्तते इति रावण एव प्रशंसति। एष मृगः एकप्लुत अतिक्रान्तशरविषयः वनगहनं प्रविष्टः। अतः रामोऽपि तत्र गतः। आर्यपुत्रविरहितायाः भयं मे अत्र उपजायते इति। आर्यपुत्रः नास्ति, लक्ष्मणोऽपि नास्ति, अतः मम भयम् इति। तदा रावणः वदति माययापहृते रामे सीतामेकां तपोवनात् हरामि रुदतीं बालाम् अमन्त्रोक्तिम् इव आहुतिम्।
मंत्रोक्तिरहिताम् आहुतिमिव येनां रामरहिताम् अहं हरामि। स्वरूपं गृहीत्वा इदानीं रावणस्वरूपं स्वीकरोति, परिव्राजकस्वरूपं परित्यज्य सीते तिष्ठ तिष्ठ कइदानीं वयं किं न जानीषे मम प्रभावः एतादृशः वर्तते, मम महिमा एतादृशः। युद्धे येन सुराः सदा नवगणाः शक्रादयो निर्जिताः दृष्ट्वा शूर्पणखा विरूपकर्णं श्रुत्वा हतौ भ्रातरौ दर्पात् दुर्मतिम् अप्रमेय बलिनं रामं विलोभ्यच्छलैः सत्त्वां हर्तुमनाः विशालनयने प्राप्तोऽस्म्यहं रावणः इति स्वपरिचयं ददाति। येन सुराः अमरगणसहिताः शक्रादयः निर्जिताः शूर्पणखा विरूपकर्णं श्रुत्वा भ्रातरौ हतौ दृष्ट्वा दर्पात् दुर्मतिम् अप्रमेय बलिनं रामं छलैः विलोभ्य त्वां हर्तुमनाः अस्मि अहं रावणः। अहं रावणो नाम आम् रावणस्य चक्षुर्विषयम् आगता क्वयास्यसि आर्यपुत्र परित्राय स्वपरित्राय सौमित्रे परित्राय स्वपरित्राय सीते श्रूयतां मत्पराक्रमः भग्नशक्रः कंपितो वित्तनाथः कृष्णसोमः मर्दितः सूर्यपुत्रः दिग्भो स्वर्गं भीतदेवैर्निविष्टं धन्या भूमिर्वर्तते यत्र सीता। शक्रः इन्द्रोऽपि मया भग्नः वित्तनाथः कुबेरः मया कंपितः सोमः कृष्टः सूर्यपुत्रः शनिः मर्दितः स्वर्गं धिक् किमर्थमिति चेत् तत्र केवलं भीताः देवाः सन्ति इयं भूमिः धन्या अत्र सीता वर्तते। आर्यपुत्रः परित्राय स्व अन्यत् किमपि रामं वा शरणमुपैहि अर्पणं वा स्वर्गस्थं दशरथमेव वा नरेन्द्र किं वा स्यात् कुपुरुष संश्रितैर्वचोभिः न व्याघ्रं मृगशिशवः प्रदर्शयन्ति। अहं व्याघ्रसदृशः एते सर्वे मानुषाः मृगशिशु समानाः ते मां कथं प्रदर्शयितुं शक्नुवन्ति। विलपसि किमिदं विशालनेत्रे विगणय मञ्च यथा तवार्यपुत्रं विपुलबलयुतो ममैष योद्धुं स सुरगणोऽपि असमर्थ एव रामः। न केवलं रामः तेन साकं सुरगणाः देवतानां समूहाः आगच्छन्ति तथापि सः मया सह योद्धुम् अशक्तः। तदा सीतायाः घोषः आगच्छति शप्तोऽसि यदि मां पृच्छति शप्तोऽसि शापं दास्यामि। अहो पतिव्रतायास्तेजः व्योहम् उत्पतितो वेगात् न दग्धः सूर्यरश्मिभिः अस्याः परिमितैर्दग्धः शप्तोऽसि इत्येभिरक्षरैः। अहं पूर्वम् आकाशे उत्पतितः सूर्यस्य किरणैरपि न दग्धः किन्तु अस्याः वचोभिः अहं दग्धः इव मम भाति। रामायणे वर्तते सीतायास्त्रिभिरक्षरैः शप्तोऽसि इति त्रीणि अक्षराणि तैः त्रिभिः अक्षरैः रावणः भीतः भवति इति। ततः भोः जनस्थानवासिनस्तपस्विनः शृण्वन्तु शृण्वन्तु भवन्तः बलादेश दशग्रीवः सीतामादाय गच्छति क्षात्रधर्मे यदि स्निग्धः कुर्याद् रामः पराक्रमम् इत्युक्त्वा तां नयति परिक्रामणि। किन्तु तदानीं तत्र जटायुः दृश्यते इति। वस्तुतः अस्मिन् नाटके रङ्गस्य उपरि जटायुः नागच्छति। जटायुषा साकं
रावणस्य युद्धम् अत्र न भवति रङ्गस्य उपरि। केवलं रावणः जटायुषः नाम कथयति। अये स्वपक्ष पवन उत्क्षेप क्षुभित वनषण्डः चण्ड चञ्चुः अभिधावत्येष जटायु आह तिष्ठेदानीम् मद्भुजा कृष्णनिस्त्रिंश कृत्तपक्षतच्युतैः रुधिरैः आर्द्रगात्रं त्वां नयामि यमसादनम् इति कृत्वा रावणः निर्गच्छति। अत्र पञ्चमः अङ्कः समाप्तिं गमिष्यति। षष्ठाङ्के सीतायाः अपहरणस्य कथां द्वौ तापसौ कथयतः। इयं हि नीलोत्पलधामवर्चसा मृणालशुष्कोज्ज्वलधनुष्ट्रहासिना निशाचरेन्द्रेण निशार्धचारिणा मृगीव सीता परिभूय नीयते। एषा खलु तत्र भवति वैदेही विचेष्टमानेव भुजङ्गमाङ्गना विधूयमानेव च पुष्पितालता प्रसह्य पापेन दशाननेन सा तपोवनात् सिद्धिरिव अपनीयते इति तत्र उपमाः भुजाङ्गमाङ्गना सर्पाङ्गना इव विचिष्टमाना विधूयमानेव पुष्पितालता इयं सीता वर्तते। प्रसह्य पापेन दशाननेन रावणेन सा तपोवनात् सिद्धिरिव अपनीयते परित्रायतां परित्रायताम्। तदनन्तरं वचनसमकाले एव दशरथस्य आनृण्यं कर्तुं मयि स्थिते क्वयास्यसि इति रावणम् आहूय अन्तरिक्षम् उत्पतितः जटायुः। जटायुषः रावणस्य च युद्धम् एतौ तापसौ वर्णयतः। एष रोषात् उद्वृत्तनयनः प्रतिनिवृत्तो रावणः एष रावणः एष जटायुः हन्त एतदन्तरिक्षे प्रवृत्तं युद्धम्। काश्यप पश्य कृव्यादीश्वरस्य सामर्थ्यं पक्षाभ्यां जटायुः एवं युध्यते इति वर्णयति। पक्षाभ्यां परिभूय वीर्यविषयं द्वन्द्वं प्रति व्यूहते तुण्डाभ्यां सुनिघृष्ट तीक्ष्णम् अचलः संवेष्टनं चेष्टते तीक्ष्णैः आयसकण्टकैरिव नखैः भीमान्तरं वक्षसो वज्राग्रैरिव दार्यमान विषमच्छैलच्छिला पाट्यते। अनेन जटायुष एवं रावणस्य उपरि आक्रमणं क्रियते इति वदति। हन्त संक्रुद्धेन रावणेन असिना क्रव्याधीश्वरः सः क्रव्याधीश्वरः जटायुः सः दक्षिणांशदेशे हतः। एकं पक्षं रावणः चिच्छेद आदिक् पतितो अत्र भवान् जटायुः। एष खलु तत्र भवान् जटायुः कृत्वा स्ववीर्य सदृशं परमं प्रयत्नं क्रीडा मयूरमिव शत्रुम् अचिन्तयित्वा दीप्तं निशाचरपते अवधूय तेजः नागेन्द्र भग्न वनवृक्ष इव अवसन्नः। नागेन्द्रः इति गजेन्द्रः। गजेन्द्रेण भग्नः वनवृक्षः यथा अधस्तात् पतति तथा जटायुः पतितः इति। स्वर्ग्योऽयमस्तु स्वर्गम् अर्हति इति स्वर्ग्यः। स्वर्ग्यः अयं जटायुः भवतु स्वर्गाय अर्हः तत्र गच्छतु। काश्यप आगम्यताम् इमं वृत्तान्तं तत्र भवते राघवाय निवेदयिष्यामः इति एतौ तापसौ निष्क्रान्तौ इति। इतः उत्तरं कथा अयोध्यां गच्छति। एतत् मूलरामायणे नास्ति। यदा सीतायाः अपहरणं जातं सीतायाः अपहरणं भरतेन न विदितम् इत्येव। अयोध्या क्व वर्तते दण्डकारण्यं क्व वर्तते।
अतः भरतः न ज्ञातवान् इत्येव रामायणकथा। किन्तु अत्र कथा एवं कल्पिता भासेन, सुमन्त्रः रामस्य विचारं ज्ञातुं भरतेन प्रेषितः। सः अत्र आगतः, किन्तु रामस्य आश्रमं शून्यमासीत्। रामोऽपि नास्ति, सीतापि नास्ति, लक्ष्मणोऽपि नास्ति। ततः सः तत्रत्यैः तापसैः विचारान् अवगच्छति। एवं सीता रावणेन अपहृता, रामलक्ष्मणौ किष्किन्धां प्रति गतौ इति एतादृशान् विचारान् ज्ञात्वा सुमन्त्रः अयोध्याम् आगच्छति। सुमन्त्रात् ज्ञायते भरतादिभिः सीतापहरणकथा इति अत्र कल्पना कृता। काञ्चुकीयः इह भोः काञ्चनतोरणद्वारम् अशून्यं कुरुते कः तत्र वर्तते इति। अहं विजय किं कर्तव्यं, किं क्रियतां? विजये निवेद्यतां भरतकुमाराय, एष खलु रामदर्शनार्थं जनस्थानं प्रस्थितः, प्रतिनिवृत्तः तत्र भवान् इति। सुमन्त्रः प्रतिनिवृत्तः इति कथ्यतां भरताय। आर्य अपि कृतार्थः। सः सुमन्त्रः आगतः इति न जाने। हृदयस्थितशोकाग्निशोषिताननमागतं दृष्ट्वैव आकुलमासीत् मे सुमन्त्रम् अधुना। यदा सुमन्त्रः आगतः, यदि सः रामलक्ष्मणौ सीताञ्च दृष्ट्वा आगतः स्यात्, तदा तस्य मुखं प्रसन्नम् अभविष्यत्। सीता अपहृता, रामलक्ष्मणौ सीतायाः अन्वेषणाय गतौ इति केवलं वार्ता लब्धा। अतः तस्य स्थितिः हृदयस्थित शोकाग्नि शोषिताननं, तस्य मुखं शोषितमेव शुष्कमेव जातम्। आगतं दृष्ट्वैव आकुलम् आसीत् मे सुमन्त्रम् अधुना। आर्य एतत् श्रुत्वा पर्याकुलमेव मे हृदयं भवति। किमिदानीं स्थिता? शीघ्रं निवेद्यताम्। आर्य इयं निवेदयामि इति मत्वा काञ्चुकीयः, अयमत्र भवान् भरतकुमारः सुमन्त्रागमनजनितकुतूहलहृदयः क्षीरवल्कलवसनः चित्रजटापुञ्जपिञ्जरितोत्तमाङ्गः इत एव अभिवर्तते। भरतस्यापि तादृशी स्थितिः। न केवलं रामः वल्कलधारी, भरतोऽपि वल्कलधारी। न केवलं रामः जटाबन्धं कृतवान्, भरतोऽपि अत्र तथैव कृतवान्। सुमन्त्रागमनजनितकुतूहलहृदयः क्षीरवल्कलवसनः चित्रजटापुञ्जपिञ्जरित उत्तमाङ्गः, उत्तमाङ्गं शिरशीर्षम् इत एव अभिवर्तते। एषः प्रख्यात सद्गुणगणः प्रतिपक्षकालः तिग्मांशुवंशतिलकः त्रिदशेन्द्रकल्पः आज्ञावशात् अखिल भूपरिरक्षणस्थः श्रीमान् उदारकलभेभ समानयानः। एतादृशः भरतः इति। अत्र तिग्मांशुवंशतिलकः, तिग्मांशुः सूर्यः, सूर्यवंशतिलकः, तिग्मांशुवंशतिलकः, त्रिदशेन्द्रकल्पः, त्रिदशाः देवताः, तेषाम् इन्द्रः महेन्द्रः, तत्समानः ईशदूनः इन्द्रः, इन्द्रकल्पः, कल्पप्रत्ययः। ईशद समाप्तौ कल्पदेश्य देशीयरः इति पाणिनिः। तस्मात् कल्पप्रत्ययः। आज्ञावशात् अखिल भूपरिरक्षणस्थः श्रीमान्
उदार कलभेभ समान यान गज समान यान गजगमन ततः प्रविशति भरतः प्रतिहारि विजये एवं उपगतः तत्र भवान् सुमन्त्रः गत्वा तु पूर्वम् अयम् आद्य निरीक्षणार्थं लब्ध प्रसाद शपथे मयि सन्निवृत्ते दृष्ट्वा किम् आगत इह अत्र भवान् सुमन्त्रः रामं प्रजानयन बुद्धि मनोभिरामं प्रजानां यानि नयनानि या च बुद्धिः यानि च मनांसि तेषां सर्वेषामपि अभिरामः रामः तादृशं रामं दृष्ट्वा आगतः किम् अयं सुमन्त्रः जयतु कुमारः अतः कस्मिन् प्रदेशे वर्तते तत्र भवान् सुमन्त्रः असौ काञ्चनतोरणद्वारे तेन हि शीघ्रं प्रवेश्यताम् यदा ज्ञापयतु कुमारः ततः प्रविशति सुमन्त्रः प्रतिहारि सुमन्त्रः सशोकं वदति कष्टं भोः कष्टं नरपति निधनं मया अनुभूतं नृपति सुतं व्यसनं मयैव दृष्टं श्रुत यः स च मैथिली प्रणाशः गुणैव वः अपराधम् आयुषा मे सर्वमपि शोककारणं मया दृश्यते अहं दीर्घजीवी वृद्धः अतः मया एतत् सर्वं द्रष्टव्यम् अभवत् मम आयुषा अपराधमिव एतु भर्ता एष भर्ता उपसर्पत्वार्यः जयतु कुमारः ताता अपि दृष्टः त्वया लोकाविष्कृत पितृस्नेहः अपि दृष्टं द्विधा भूतम् अरुन्धती चारित्रम् अपि दृष्टं त्वया निष्कारणावहित वनवासं सौभ्रात्रं किं रामः दृष्टः किं सीता दृष्टा किं लक्ष्मणः दृष्टः इति न पृच्छ्यते अपि तु लोकाविष्कृत पितृस्नेहः त्वया दृष्टः किम् अत्र पितृस्नेह एव मूर्तिमान् रामः इति सीता दृष्टा इति न पृच्छ्यते अपि दृष्टं द्विधा भूतम् अरुन्धती चारित्रम् अरुन्धती पातिवर्त्ये प्रसिद्धा खलु तस्मात् अरुन्धती चारित्रमेव द्विधा भूतम् अन्यद् रूपं गृहीत्वा अत्र आगतं तद् दृष्टं किम् लक्ष्मणः दृष्टः वा इति न पृच्छ्यते निष्कारण आवहित वनवासं सौभ्रात्रं दृष्टं वा सौभ्रात्रं सुभ्रातुः भावः सौभ्रात्रं तादृशं सौभ्रात्रमेव लक्षणरूपेण वर्तते तत् दृष्टं वा इति पृच्छति सुमन्त्रः सचिन्तः तिष्ठति भर्तृतारकः खलु आर्यः पृच्छति राजकुमारः भरतः पृच्छति भवान् किमपि अनुक्त्वा केवलं स्थितः भवती किं मां पृच्छति अति महान् खलु आयासः सन्तापात् भ्रष्टहृदयः अपि मार्गात् प्रतिनिवृत्तः तत्र भवान् कुमारः त्वन्नियोगात् रामदर्शनार्थं जनस्थानं प्रस्थितः कथम् अहम् अन्तरा प्रतिनिवर्तिष्ये आयासेन रामवासस्थानपर्यन्तम् अगत्वा मध्यादेव किं भवान् प्रतिनिवृत्तः इति पृच्छति तथा अहं कथं कर्तुं शक्नोमि तव आज्ञा आसीत् जनस्थानं प्रति गन्तव्यं कथं मध्ये अहं निवर्तिष्ये किन्नु खलु क्रोधेन वा लज्जया वा आत्मानं न दर्शयन्ति ते त्रयः सीता राम लक्ष्मणाः मद्विषये क्रोधात् अथवा एतादृशाः जनाः अपि द्रष्टव्या वा इति लज्जया आत्मानं तुभ्यं न दर्शयन्ति किम् कुमारः कुतः क्रोधो विनीतानां लज्जा वा कृतचेतसां मया दृष्टं तु तच्छून्यं तैर्विहीनं तपोवनं तादृशानां विनयवतां
तादृश विद्यावतां क्रोधः कथं सम्पद्यते? ते क्रुद्धाः इति सम्भावयितुमपि न शक्यते। कृतचेतसां सर्वदा तेषां मनः शुद्धं, तेषां लज्जा इति कथं भवति? अतः किन्तु किमभूत् चेत् अहं जनस्थानं गतवान्, किन्तु तत्र ते न दृष्टाः। तच्छून्यं जनस्थानं मया, तपोवनं मया दृष्टम्। अथ क्व गताः इति श्रुताः, ते इदानीं तत्र न सन्ति, तर्हि स्थानान्तरं गताः। तद्विषये क्व गताः इति श्रुतं वा? अस्ति किल किष्किन्धा नाम वनौकसां निवासः, तत्र गताः इति श्रुताः। मया तु एवं श्रुतं। रामलक्ष्मणौ तत्र न स्तः, अपि तु किष्किन्धां गतौ इति मया श्रुतं। किष्किन्धा नाम का? वनौकसां निवासः। ओकः, ओकस् गृहम् इत्यर्थः। वनौकाः, वनमेव ओकः ईशान्ते वनौकसः, कपयः इत्यर्थः। वनौकसां निवासः किष्किन्धा नाम वर्तते, तत्र गताः इति श्रुताः। अन्त अविज्ञातपुरुषविशेषः खलु वानराः, दुःखिताः तदेव सन्ति। वानराः अयमेतादृशः श्रेष्ठः पुरुषः, अयमेतादृशः विद्वान् इति न जानन्ति। तेषां तादृशज्ञानमेव नास्ति, केवलं वनौकसः। अतः यदि एते तत्र गताः अतीव दुःखं वसन्ति, दुःखेन वसन्ति। तत्र एतेषां महिमानं, एतेषां ज्ञानं ज्ञातुं वनौकसां कथं शक्तिः वर्तते? कुमार, तिर्यग्योनयोऽपि उपकृतम् अवगच्छन्ति, किन्तु यद्यपि ते वनौकसः प्राणिनः, तिर्यग्योनयः, तिर्यग्जन्तवः, तथापि अन्यैः यत् उपकृतं, यः उपकारः कृतः, तद्विषये तेषां ज्ञानं वर्तते। तादृशाः ते वानराः। तात कथमिव? तदानीं कथां कथयति। सुग्रीवो भ्रंशितो राज्यात् भ्रात्रा ज्येष्ठेन वालिना कृतदारो वसन् शैले तुल्यदुःखेन मोक्षितः। तत्र सुग्रीवः इति वर्तते वानरराजः। सः राज्यात् ज्येष्ठेन भ्रात्रा वालिना भ्रंशितः, कृतदारश्च। अतः तुल्यदुःखेन रामेण सः मोक्षितः, तस्मात् कष्टात् सः मोक्षं प्रापितः। कथं तुल्यदुःखेन इति वदसि? सः हृतदारः इति, तुल्यदुःखेन रामेण मोचितः, कथमिदम्? अन्त सर्वमुक्तमेव मया, मया एतद् वक्तुं न अपेक्षितं, तथापि वाग्वेगेन एतत् उक्तमेव। प्रकाशं वदति, कुमार, न खलु किञ्चित् ऐश्वर्यभ्रंशतुल्यता मम अभिप्रेता। तात किं गूहसे? मुखे मुखदर्शनेनैव ज्ञायते, त्वया किमपि आच्छाद्यते, निगूह्यते इति। स्वर्गं गतेन महाराज पादमूलेन शापितः स्याः इति सत्यं न ब्रूयात्। दशरथस्य पादमूलं कृत्वा अहं शपथं करिष्यामि, सत्यं वद। सा गतिः श्रूयतां वैरं मुनिजनस्यार्थे रक्षसा महता कृतं सीता मायामुपाश्रित्य रावणेन ततो हृता इति सत्यं वदति। कथं हृतेति?
मम भ्रातृजाया जनकस्य पुत्री केनापि अपहृता इति कथं सोढुं शक्यते इति भरतः मूर्छां गच्छति। समाश्वसी समाश्वसी पुनः समाश्वस्य पुनः संज्ञां प्राप्य वदति भोः कष्टम् पित्रा च बान्धव जनेन च विप्रयुक्तो दुःखं महत् समनुभूय वनप्रदेशे मा भार्या वियोगम् उपलभ्य पुनर्ममार्यो जीमूत चन्द्रैव खे प्रभया वियुक्तः। जीमूतः मेघः जीमूत चन्द्रः मेघेन आवृतः चन्द्रः सः प्रभया वियुक्तः भवति। यदा मेघः आच्छादयति तथा अयं रामः अपि भार्यया वियुक्तः सः कथं वर्तते भार्या वियोगमुपलभ्य पुनर्ममार्य भोः किमिदानीं करिष्ये भवतो दृष्टम् अनुगच्छतु मां तातः यदा ज्ञापयति कुमार न खलु गन्तव्यं देवीनां चतुश्शालमिदम् अनुगच्छतु मां तातः इत्युक्त्वा भरतः कैकेय्याः अन्तःपुरं प्रवेष्टुम् इच्छति। इदम् अन्तःपुरम् अत्र सहसा न प्रवेष्टव्यम् इति सुमन्त्रः मध्ये वदति। अत्रैव मे कार्यम् अत्रैव मम कार्यं वर्तते। तस्य कोपः क्रोधः तादृशः उत्थितः मम मातुः कैकेय्याः कारणात् न केवलं रामस्य वनगमनम् अपि तु रक्षोभिः सीतायाः अपहरणं जातम् तां प्रति किं ब्रूयाम् इति कोपः तस्य। अत्रैव मे कार्यं भोः कैः प्रतिहारे जयतु भर्तृदारकः विजय खल्वा विजये मम आगमनं निवेदय अत्र भवत्यै कथमस्यै भट्टिन्यै निवेदयामि कौसल्या वा सुमित्रा वा कैकेयी वा तस्यै निवेदयामि या मां राजानम् इच्छति भरतो राजा भवतु इति यया उक्तं तस्यै वद भरतः आगतः इति। भरतः तथा ततः कैकेयी प्रति प्रविष्टा विजये मां प्रेक्षितुं भरतः आगतः भटिनी तथा भर्तृदारकस्य रामस्य सकाशात् तात सुमन्त्रः आगतः तेन सह भर्तृदारको भरतो भट्टिनीं प्रेक्षितुम् इच्छति किल केन खलु उद्घातेन माम् उपालप्स्यते भरतः कीदृशं सन्दर्भम् आश्रित्य इदानीं मां निन्दिष्यति भरतः दिने दिने निन्दते स्म इदानीं किमपि नूतनं कारणम् आगतं स्यात् तस्मात् सः आगतः इति केन खलु उद्घातेन माम् उपालप्स्यते भट्टिनी किं प्रविशतु भर्तृदारकः गच्छ प्रवेशयेत् जयतु भर्तृदारकः प्रविशतु किल विजये किं निवेदितम् आमां तेन हि प्रविशावः जाता जाता इति पुत्र इत्यर्थः पुत्र विजया मन्त्रयते रामस्य सकाशात् सुमन्त्रः आगतः इति अतः परं प्रियं निवेदयामि अत्र भवत्यै न केवलं सुमन्त्रः आगतः इति इतोपि तुभ्यं यत् प्रियं तादृशीं वार्ताम् अहम् इदानीं निवेदयिष्यामि। जाता अपि कौसल्या सुमित्रा च शब्दापयितव्ये ते द्वे अत्र आगच्छतां तदानीं सर्वाः वयं श्रोष्यामः अपि ते अपि अत्र आनेतव्ये न खलु ताभ्यां श्रोतव्यम् त्वया एकाकिन्या श्रोतव्यम् एतत्
किन्नु खलु भवेत् भण जाता जाता वद श्रूयताम् यस्वराज्यं परित्यज्य त्वन्नियोगात् वनं गतः तस्य भार्या हृता सीता पर्याप्तस्ते मनोरथः तव आशा कीदृशी आसीत् रामस्य विषये केवलं रामः वनं गत्वा कष्टम् अनुभवतु इति एतावद्वा ततोपि अधिकं जातं तस्य भार्या राक्षसा हृता इदानीं तव सन्तोषः जातः खलु हन्तभो सत्त्वयुक्तानाम् इक्ष्वाकूणां मनस्विनां वधू प्रदर्शनं प्राप्तं प्राप्यात्र भवति इक्ष्वाकवः मनस्विनः सत्त्वयुक्ताः आसन् किन्तु भवतीं वधूं प्राप्य स्नुषारूपेण त्वम् आनीय वध्वाः इक्ष्वाकुवंशवध्वाः सीतायाः अपि प्रदर्शनं जातम् रक्षोभिः प्रदर्शनम् इदानीं सन्तोषो वा भवतु इदानीं कालः कथयतु कैकेयी चिन्तयति तस्याः मनसि रहस्यमासीत् तद् रहस्यम् एतावत्पर्यन्तं नोक्तं किन्तु इदानीं भरतः एवं क्रुद्धः अतः तस्मै सत्यं कथितव्यं किमर्थम् अहं रामस्य वनगमनं याचितवती तद् रहस्यं हृदये वर्तते तदिदानीं वक्तव्यं तद्वक्तुं कालः उपागतः जाता त्वं न जानासि महाराजस्य शापम् महाराजस्य दशरथस्य विषये यः शापः आसीत् तं शापं त्वं न जानासि किं शक्तो महाराज महाराजस्य विषये शापः आसीत् किम् सुमन्त्रा आचक्ष विस्तरेण त्वं सर्वं जानासि शापस्य वृत्तान्तं तं वृत्तान्तं भरताय निवेदय यदा ज्ञापयति भवति कुमार श्रूयतां पुरा मृगयाङ्गतेन महाराजेन कस्मिंश्चित् सरसि कलशं पूरयमाणो वनगज बृंहितानुकारि शब्द समुत्पन्न वनगज शङ्कया शब्दवेधिना शरेण विपन्न चक्षुषो महर्षेः चक्षुर्भूतो मुनितनयो हिंसिताः पुरा एवं भूतं दशरथस्य यौवनकालः तस्य पुत्राः न सञ्जाताः तदानीं तस्मिन् काले मृगयार्थं वनं गतः तत्र दूरतः सः शब्दं शुश्राव वनगजः यदा शुण्डया जलं पिबति तदा यादृशः शब्दः तादृश एव शब्दः तेन श्रुतः तत्र वनगजः वर्तते इति कृत्वा तदुद्देशेन सः बाणं निससर्ज किन्तु तत्र कश्चन मुनिकुमारकः आसीत् सः घटेन जलं पूरयति स्म तादृश जलस्य शब्दः अनेन श्रुतः शब्दवेधिना शरेण सः विव्याध सः शरः तं मुनिकुमारं हतवान् हिंसित इति शान्तं पापं शान्तं पापं ततस्तमेवं गतं दृष्ट्वा तेनोक्तं मुदितस्यान्ते मुनिना सत्यभाषिणा यथाहं भोस्त्वमप्येवं पुत्रशोकात् विपत्स्यसे माता पितरौ द्वावपि अन्धौ मुनिकुमारः अचक्षुषोः तयोः अयं मुनिकुमार एव चक्षुरासीत्
तथा तौ सर्वत्र नयति स्म। तादृशः मुनिकुमारः निष्कारणं दशरथेन हतः। तदा तयोः मातापित्रोः कीदृशः शोकः। अतः रुदितस्य अन्ते, बहु रुदितं ताभ्यां, रुदितस्य अन्ते मुनिना सत्यभाषिणा उक्तं, यथा अहं त्वमपि एवं पुत्रशोकात् विपत्स्यसे। पुत्रशोकेन यथा अहं म्रिये तथा त्वमपि पुत्रशोकात् म्रियस्व इति शापः। पुत्रशोकः दशरथस्य कथं भवति? तस्य पूर्णा प्रीतिः रामे, तथा च यदि सः शापः सत्यतां प्राप्नुयात् तदा रामः म्रियेत। तादृशमरणशोकेन अयं दशरथः म्रियेत। पुत्रशोकः अन्यथा गतम्। अतः अन्यरूपेण पुत्रशोकः अस्य जायताम्। यदि रामः वरं प्रेष्यते तादृशपुत्रशोकेन दशरथः म्रियते, शापः पूर्णः भवति, रामस्तु रक्षितः भविष्यति इति दृष्ट्या मया रामस्य वनगमनं याचितम्। यथा अहं भोः त्वमप्येवं पुत्रशोकात् विपत्स्यसे। नन्विदं कष्टं नाम जाता एतन्निमित्तम् अपराधे मां निक्षिप्य पुत्रको रामो वनं प्रेषितः न खलु राज्यलोभेन। राज्यलोभेन सह वनं न प्रेषितः, अपि तु रामस्य प्राणाः रक्ष्यन्ताम् इति तदर्थं सः तत्र प्रेषितः। पुत्रको रामो वनं प्रेषितः न खलु राज्यलोभेन। अपरिहरणीयो महर्षि शापः पुत्र विप्रवासंविना न भवति। अथ तुल्ये पुत्र विप्रवासे कथम अहम अरण्यं न प्रेषितः। अतः यदि यदि तादृशी बुद्धिः तव अभविष्यत् तर्हि मां प्रेषयितुं त्वम् अर्हा अभविष्यः। मां कुतः न प्रेषितवती? जाता मातुलकुले वर्तमानस्य प्रकृतिभूतस्ते विप्रवासः। बहूनि वर्षाणि हे भरत त्वं मातुलकुले अवसः, तत्रैव वासं कृतवान् असि। अतः तव विप्रवासः सदा सिद्धः एव। तेन दशरथस्य पुत्रशोकः न भवति। अतः एवम्। अथ 14 वर्षाणि किं कारणम् अवेक्षितानि? 9-5 वर्षाणि रामः तत्र भवतु इति 14 वर्षाणि इति तत्र किं का अपेक्षा आसीत्? अल्पकालः सः प्रेषणीयः आसीत्। 14 वर्षाणि इति किमर्थम् उक्तवती? जाता 14 दिवसाः इति वक्तुकामया पर्याकुलहृदयया 14 वर्षाणि इति उक्तम्। इदानीं कथां कथयसि त्वं? यदि एतत् सत्यं, गुरुजनाः वर्तन्ते खलु, वसिष्ठ वामदेवादयः, बहवः मन्त्रिणः, ऋषयश्च, तैः इदं ज्ञातं वा अथवा इदानीं कल्पयित्वा वदसि? कुमार, वसिष्ठ वामदेव प्रभृतीनाम् अनुमतं विदितञ्च ते सर्वे अन्वमन्यन्त माम्। एवं वद। तेषाम् अनुमतिं प्राप्य तेषाम् आज्ञया एव एतत् कृतं। सर्वैः विदितमेव, तैः विदितं
किन्तु पुत्रेभ्यः न कथितम्। यदि पूर्वमेव पुत्रेभ्यः कथ्यते तदानीं शापस्य पूर्वमेव ज्ञायते चेत् तदानीं न भवति खलु। हन्त त्रैलोक्यसाक्षिणः खल्वेते इति वसिष्ठवामदेवादयः त्रैलोक्यसाक्षिणः दिष्ट्या अनपराधः अत्र भवति। यदि एतत् सर्वं सत्यं मातः तव अपराधः नास्ति, अनपराधः अत्र भवति। अम्बा यत् भ्रातृस्नेहात् समुत्पन्नमन्युना मया दूषिता अत्र भवति तत्सर्वं वर्षयितव्यम्। मया सत्यं न ज्ञातं। मम भ्रातरि रामे मम स्नेहः, तादृशस्नेहेन प्रेरितः अहं त्वाम् अन्यैः वचोभिः निन्दितवान्। तस्मात् क्षमस्व। मर्शनं नाम क्षमा, मर्शयितव्यम्। अम्बा अभिवादये। जाता का नाम माता पुत्रकस्य अपराधं न मर्शयति। उत्तिष्ठ उत्तिष्ठ, कोत्र दोषः? अनुगृहीतोऽस्मि, आपृच्छामि अत्र भवतीम्। अद्यैव अहम् आर्यस्य साहाय्यार्थं कृत्स्नं राजमण्डलम् उद्योजयामि। एतादृशी कथा मूलरामायणे नास्ति। भरतः वदति इदानीं रामः कष्टे वर्तते, तस्य भार्या रावणेन अपहृता, तस्य साहाय्यार्थं सर्वं राजमण्डलम् अत्र समाहूय सैन्यं तत्र प्रेषयिष्यामि रामस्य साहाय्यार्थम्। अद्यैव अहम् आर्यस्य साहाय्यार्थं कृत्स्नं राजमण्डलम् उद्योजयामि। अयमिदानीं वेलामिमां मत्तगजान्धकारां करोमि सैन्यौघलेशरन्धां बलैस्तरद्भिश्च नयामि तुल्यं ग्लानिं समुद्रं सह रावणेन। रावणस्य समुद्रस्य च ग्लानिम् अहं नयामि। तत्र गत्वा समुद्रं तीर्त्वा रावणं हत्वा सीताम् आनेतुम् अहं साहाय्यं करिष्यामि। अये शब्द इव तूर्णज्ञायतां शब्दः। जयतुकुमारः इमं वृत्तान्तं श्रुत्वा ज्येष्ठभट्टिनी मोहं कथा। अत्र एतादृशः संवादः प्रवृत्तः। एतादृशस्य संवादस्य कथा कैरपि कौसल्यायै कथिता। सा कौसल्या सीताहरण वार्तां श्रुत्वा एवं मूर्छितवती। कथं मोहम् उपगता अम्बा, ये हि जाता आर्याम् आश्वासयिष्यावः यदाज्ञापयति अम्बा। कृत्वा निष्क्रान्ताः सर्वे इति षष्ठः अङ्कः। अस्माकं कालस्तु अवस्थितः, एकः अङ्कः अवशिष्टः। आगामि शनिवासरे तदपि द्रक्ष्यामः। विशेषः कः इति चेत् भासस्य एष गुणः। यानि पात्राणि मूलकाव्ये दुष्टानि इति दृश्यन्ते तेष्वपि अदुष्टत्वं, शिष्टत्वं, उत्तमत्वं सः आनयति। अतः अत्र कैकेय्यावपि दोषं परिहृतवान् इति एष एव भासस्य विशेषः। अतः भासः श्रेष्ठः नाटककारः इत्यत्र न संशयः। कथायाः परिसमाप्तिं सप्तमाङ्के वयं द्रक्ष्यामः। सर्वेभ्यो नमः।